शीतवन्तं सुवर्णसदृशं प्रभो दीर्घबाहुं बृहस्कन्धं वन्दे नागाङ्गभूषणम् अखिलजगदभिवृद्धिरस्तु श्रीमत्कमलायुवती करकमलपलितपादकमलधूली पटलपाटलितभुजपरिखचतुष्टयस्य करकलितशङ्खचक्रशार्ङ्गकौमोदकी नन्दकस्य भुजबलमिदधिगतयेन सदसहस्रस्य निशितशरशतनिहतरजलीचरवमुरुदितबहुलरुधिरधारा शमितनिखिललोकतापस्य मत्स्यकूर्मवराह नारसिंह वामन परशुराम राघव बलभद्रकृष्णकलिकप्रादुर्भावदश परिपालक जगत्त्रयस्य अस्य देवदेवस्य भगवतो नारायणस्य पाञ्चाग्निकदिव्यगलोत्सव संघर्षणार्थम् त्रिभुवनागारचरितसकलभक्षिराजः मन्दरमधितमहाजलधिसुधाहरण समय समरविजित सकलासुरगणः सुवर्णवर्णश्यामाम्बरधरः पक्षच्छन्दालङ्कारदीप्यमानरज्यावयवः करयुगलधृतकनकराजीवः कटितटविघटितकनकमेखला किङ्किणी समरसः ललाटतनोदञ्चत्तरलताम्रचूडः प्रलयसमयसमुदितमहाम्बुवाह सङ्गातभीषणाकृतिः पक्षमाले युगलविक्षेप वेगनाथोद्योताण्डवितमहाजलधिमण्डलहार यज्ञोपवेद कटिसूत्रावतंसकः किङ्किणीकृतमहाष्टनागः नरकान्तकरथः सर्पान्तकः गरुडः प्रीतियुक्तप्रसन्नः सकलदेवता समाह्वानार्थम् ध्वजदण्डाग्रे प्रतिष्ठापितः सन्निधानं वर्धत्वात् अण्डमण्डलम्